चतुर्थोऽध्यायः। हरिः ॐ बिभ्राट् बृहत् पिबतु सोम्यम् मध्वायुर्दधग्नपताववृणोतम् वातजोतो जो अविरक्षति तमना प्रजाः पुपोख पुरुदा विराजते उदुत्यञ्जात वेदसन्देवम् वहन्ति केतवः दृशे विश्वाय सूर्यम् जेनापावकचक्षसा भुरण्यन्तम् जनाम् अनु त्वम् वरुण पश्यसि दैव्यावद्वर्जो आगतगौरथेन सूर्यत्वचा गर्वाजग्नगौ समञ्जाते तम् प्रज्ञतायम् वेनस्य तरान् देवानाम् तम् प्रज्ञथा पूर्वथा विश्वथे मथा ज्येष्ठतातिम्बरहि खदगुम् स्वर्विदम् प्रतीचेताम् व्रजनन्दो हसे दुर्निवाशुञ्जयन्तमनुया सुवर्धसे अयम् वेनश्चोदयप्रश्निगर्भाज्योतिर्जरायुरजत्सो विमाने इममपाग्गोसङ्गमे सूर्यस्य शेषो न विपरामतिभिर्हन्ति चित्रम् देवानामुदगादनीकम् चक्षुर्मित्रस्य वरुणस्याग्नेः आप्रात्या वा पृथिवी अन्तरिक्षगो सूर्य आत्मा जगतस्तुभश्च आन इडाभिर्वेदथे सुषष्टि विश्वानरः सविता देव एतो अपि यथा जुवानो मत्सथानो विश्वान् जगदभिवितवे मनीखा यदध्यकच्रवृत्रहन्नुदगा अभिसूर्ज सर्वान्तदेन्द्रदेवशे तरणिर्विश्वदर्शतो ज्योतिर्क्रदशि सूर्ज विश्ववाभासिरोचनम् तत्सूर्यस्य देवत्वम् तन्महित्वम् मद्याकर्तो विततग्गो सञ्झभार जदेदयुक्तः हरितः सदस्तादात्रात्रिवासस्तनुते शिवस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपम् कृणुते द्यौरूपस्थे अनन्तमन्यदृश्यस्य पाजः कृष्णमन्यदरितः सम्भरन्ति बल्महामसि सूर्यबडादित्यवहाम् असि महस्ते सतो महिमा पलस्यते धा देवमहासि बट् सूर्यस्रवसावहाम् असि सत्रा देवमहाम् असि मुन्ना देवानामसूर्यः पुरोहितो विभुज्योतिरदाभ्यम् श्रायन्त इव सूर्यम् विश्वेन्दिन्द्रस्य भक्षता वसूनिजाते जनमान ओजसा प्रतिभागन्नदीधिमा अद्या देवा उदिता सूर्यस्य निरग्गो हसः पिप्रेता निर्वद्यात तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उदद्योः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतम् मर्त्यम् च हिरण्ययेन सविता रथेन देवो जातिभुवनानि पश्यन् ॐ तत्सत्।